संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। यत्र यत्र गच्छसि पश्य तत्र संस्कृतम्। संस्कृते संरक्षणं कुरु, संस्कृते संरक्षणं कुरु। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। संस्कृतेन सम्भाषणं कुरु, जीवनस्य परिवर्तनं कुरु। जीवनस्य लक्ष्यमस्ति किम्? जीवनस्य लक्ष्यमस्ति किम्? जीवनस्य लक्ष्यमेव संस्कृतस्य वर्धनम्। स्फूर्तिरस्ति तत्र प्रीतिरस्ति, स्फूर्तिरस्ति प्रीतिरस्ति संस्कृतस्य वर्धने। जिजीविषाम संस्कृताय, रक्षयाम संस्कृतिं, समर्पयाम संस्कृतिं।